ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಶ್ರೀಮಾತ್ರೇ ನಮಃ. ಓಂ ಲಬ್ಧರಾಗಾಯೈ ನಮಃ. ಶ್ರೀಮದ್ದೇವಿ ಭಾಗವತ மகாபுராண மூல பாராயணம் ஸ்கந்தம் 3 அத்தியாயம் 13 விஷ்ணு செய்த தேவி யஜ்ஞம். ओम नमः चंडिकायै राजवाच हरिणा तु कथं यज्ञः कृतः पूर्वं पितामह जगत्कारणरूपेण विष्णुना प्रभविष्णुना के सहायास्तु तत्रासन् ब्राह्मणा के महामते ऋद्विजो वेदतत्त्वज्ञाः तन्मे ब्रूहि परन्तप पश्चात् करोम्यहं यज्ञं विधिदृष्टेन कर्मणा श्रुत्वा कृतं यागम् अंबिकाया समाहितः व्यास उवाच राजन् शृणु महाभाग विस्तरं परमाद्भुतं यथा भगवता यज्ञः कृतश्च विधिपूर्वकः. विसर्जिता यदा देव्या दत्त्वा शक्तिश्च तास्त्रयः काजेशा पुरुषा जाता विमानवरमास्थिताः प्राप्ता महार्णवं घोरं त्रयस्ते विबुधोत्तमाः चक्रुस्थानानि वासार्थं समुत्पात्य धरांसिताः आधारशक्तिरचला मुक्ता देव्या स्वयं ततः तदाधार स्थिता जाता धरामेधसमन्विता मधुकैटभयोर्मेधः संयोगान् मेदिनी स्मृता धारणाच्च धरा प्रोक्ता पृथ्वी विस्तारयो गतः मही चापि महीयस्त्वादत्तता सा शेषमस्तके गिरयश्च जातरूपमयो मेरुः बहुयो जनपविस्तरः कृतो मणिमयै शृङ्गैः शोभितः परमाद्भुतः मरीचिर्नारदोत्रिश्च पुलस्त्य पुलः क्रतुः दक्षो वसिष्ठ इत्येते ब्रह्मणप्रथितासुता मरीचे कश्यपो जातो दक्षकन्या त्रयोदशः ताभ्यो देवाश्च दैत्याश्च समुत्पन्ना अनेकशः ततस्तु काश्यपी सृष्टिः प्रवृत्ता चातिविस्तरा मनुष्य पशु सर्पादि जातिभेदैरनेकदा ब्रह्मणश्चार्धदेहात् मनुस्वयंभुवोद्भवत् शतरूपा तथा नारी सञ्जातवामभा एवं सृष्टिं समुत्पाद्य भगवान् कमलोद्भव सकार ब्रह्मलोकञ्च मेरुशृङ्गे मनोहरं वैकुण्ठं भगवान् विष्णु रमारमणमुत्तमं क्रीडास्थानं सुरम्यञ्च सर्वलोकोपरि स्थितं शिवोऽपि परमं स्थानं कैलासाख्यां चकारः समासाद्य भूतगणं विजहार यथा रुचि स्वर्गास्त्रिविष्टपो मेरुशिखरोपरि कल्पितः तच्च स्थानं सुरेन्द्रस्य नानारत्नविराजितं समुद्रमदनात् प्राप्तः पारिजाततरोत्तमः चतुर्दन्तस्तथा नागः कामधेनुश्च कामदात् उच्चैस्रवस्तथाश्वो वै रम्भायप्सरसस्तथा धन्वन्तरिश्चन्द्रमाश्च सागराश्च समुद्भवौ स्वर्गात् स्थितौ विराजेते देवौ बहुगणैर्वृतौ एवं सृष्टिसमुत्पन्ना त्रिविधा नृपसत्तम देवतेर्यं मनुष्यादिभेदैर्विविधकल्पिता अण्डजा श्वेतजाश्चैव चोद्भिजाश्च जरायुजाः चतुर्भेदैः समुत्पन्ना जीवा कर्मयुता किल एवं सृष्टिं समासाद्य ब्रह्म विष्णु महेश्वराः विहारं स्वेषु स्वानेषु चक्रु सर्वे एतेप्सितम् एवं प्रवर्तिते सर्गे भगवान् प्रयुच्यतः महालक्ष्म्या समं तत्र चिक्रीटभुवनेष्वगे एकस्मिन्
यत्र दृष्ट्वा महामायां मन्त्रश्चासादितः शुभः स्मृत्वा तां परमां शक्तिं स्त्रीभावं गमितो यया यज्ञं कर्तुं मनश्चक्रे अम्बिकाया रमापतिः उत्तीर्य भुवनात् तस्मात् समाहूय महेश्वरं ब्रह्माणं वरुणं चक्रं कुबेरं पावकं यमं वसिष्ठं कश्यपं दक्षं वामदेवं बृहस्पतिं संभारं कल्पयामास यज्ञार्थं चातिविस्तरं महाविभव संयुक्तं सात्विकं च मनोहरं मंडपं विदतं तत्र कारयामास शिल्पिभिः ऋद्विजो वरयामास सप्तविंशतिसुव्रतान् सिद्धिश्च कारयामास वेदैश्चैव सुविस्तराः प्रजेभिर्ब्राह्मणाः जुहुवुस्ते हविकामं विधिवत् परिकल्पिते कृते तु वितते होमे वागुवाचा शरीरिणि विष्णुं तदा समाभाष्य सुस्वरा मधुराक्षरा विष्णो त्वं भवद्देवानां हरे श्रेष्ठ तमक् सदा मान्यश्च पूजनीयश्च समर्थश्च सुरेष्वपि सर्वे त्वाम् अर्चयिष्यन्ति ब्रह्माद्याश्च सवासवाः प्रभविष्यन्ति भो भक्त्या मानवा भुवि सर्वतः वरदस्त्वं च सर्वेषां भविता मानवेषु वै कामदः सर्वदेवानां परमपरमेश्वरः सर्वयज्ञेषु मुख्यस्त्वं पूज्य सर्वैश्च याज्ञिकैः त्वां जना पूजयिष्यन्ति वरदस्त्वं भविष्यति शरणस्त्वञ्च सर्वेषां भविता पुरुषोत्तम पुराणेषु च सर्वेषु वेदेषु विदतेषु च त्वं वै पूज्यतमकामं कीर्तिस्तव भविष्यति यदा यदा हि धर्मस्य ग्लानिर्भवति भूतले तदांशेनावतीर्याशु कर्तव्यं धर्मरक्षणम् अवतारासु विख्याताः पृथिव्यां तव भागशः भविष्यन्ति धरायां वै माननीय महात्मनाम् अवतारेषु सर्वेषु नानायोनिषु माधव विख्यात सर्वलोकेषु भविता मधुसूदन अवतारेषु सर्वेषु शक्तिस्ते सहचारिणी भविष्यति ममांशेन सर्वकार्यप्रसादिनी वाराहि नारसिंही च नानाभेदैरनेक नानायुधा शुभाकाराः सर्वाभरणमण्डिताः ताभिर्युक्तः सदा विष्णु सुरकार्याणि माधव साधयिष्यसि तत्सर्वं मद्दत्त वरदानतः तास्त्वया नवमन्तव्याः सर्वदा गर्भलेशतः पूजनीय प्रयत्नेन माननीयश्च सर्वथा नूनं ता भारते कंठे शक्तयः सर्वकामदाः भविष्यन्ति मनुष्याणां पूजिता प्रतिमासु च तासां तव च देवेश कीर्ति स्यादखिलेष्वपि द्वीपेषु सप्तस्वपि च विख्याता भुवि मण्डले ताक्षत्वं त्वै महाभाग मानवा भुवि मण्डले अर्चयिष्यन्ति वाञ्छार्थं सख पूजयिष्यन्ति वेदोक्तैः मन्त्रैर्नापजपैस्तथा महिमा तव भूर्लोके स्वर्गे च मधुसूदनं पूजनाद्देव देवेश वृद्धिमेषति मानवैः व्यासोवाच इति दत्त्वा वरान् वाणी वीररामकसम्भवा भगवानपि प्रीतात्मा हे भवच्चुर्वणादिवत् समपि विधिवत् यज्ञं भगवान् हरिरीश्वरः विसर्जयित्वा तान् देवान् ब्रह्मपुत्रान् मुनीनत जगामानुचरैः सार्धं वैकुण्ठं गरुडध्वजः स्वानि स्वानि च दृश्यानि पुनः सर्वे सुरास्ततः मुनयो विस्मिता वार्तां कुर्वन्तस्ते परस्परं ययुः प्रमुदिता कामं स्वाश्रमान् भावना श्रुत्वा वाणीं परमविशदां व्योमजां श्रोत्ररम्यां सर्वेषां वै प्रकृतिविषये भक्तिभावश्च जातः चक्रुः सर्वे द्विजमुनिगणाः पूजनं भक्तियुक्ताः तस्या कामं निखिलफलदं चाकमुक्तं मुनीन्द्राः इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्र्यां संहितायां तृतीयस्कन्धे अम्बिकामकस्य विष्णुनानुष्ठानवर्णनं नाम त्रयोदशोऽध्यायः। ओं श्री जगदम्बार्पणमस्तु।